अस्य देवदेवस्य सच्चिदानन्दविग्रहस्य अनन्तकोटिसूर्यप्रभावितस्य श्री विश्वेश्वरस्य ब्रह्माण्डकण्डयोर्मध्ये आधारसिद्धि श्रीकूर्मवराहानन्दसिंहभिषिते लवणेश्वरादिक्षीरोदात्मे भरुते जम्बू महासुवर्गाले 50 कोटि भूमतले लक्षयोजनविस्तीर्ण जम्बूद्वीपे हरिवर्षेवादिपूर्व दक्षिणे सेतुभद्रमयायोत्तरे सहस्रयोजनविस्तृते भरतवंशे प्रजापतिक्षेत्रे दण्डकारण्ये कर्मभूमौ योग्यावतनामाय काशी काञ्ची अवन्तिकापुरी द्वारिचा मोक्षपरिराज्ये श्रीरङ्ग श्रीशैलाक्षेत्र समन्विते रङ्गभङ्गकलिङ्ग काश्मीर काम्बोज कामरूप सौवीर सौराष्ट्र महाराष्ट्र चोळ बङ्गाल गुणमयाळ